ॐ श्री कनकधारा स्तोत्रम् अथ ध्यानम्। या श्री स्वयं सुकृतिनाम् भवनेष्वलक्ष्मी पापात्मनाम् कृतधियाम् हृदयेषु बुद्धि श्रद्धा सताम् कुलजना प्रभवस्य लज्जा ताम् त्वाम् नतास्म परिपालय देवि विश्वम् अङ्गम् हरे पुलकभूषणमाश्रयन्ते मृङ्गाङ्गनेव मुकुलाभरणम् तमालम् अङ्गे कृता गिरविभूतिर्वाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मूर्धा महोर्विदधति वदने मुरारे प्रेमात्र प्राप्रणहितानि गतागतानि मालादिशोर्मधुकरीयमहोत्पलेया श्रामे श्रियम् दिशतु सागरशाम्भवाय विश्वामरेन्द्र पदवी प्रमदानदाक्ष मानान्द हेतुरधिका मुरविद्युषोऽपि ईशान् निषेधतु मयि क्षणमीक्षणार्धम् मिन्देवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगाम्यमुदा मुकुन्द मानान्दकन्दमणिमेघमनान्ततन्त्रम् आकेकरस्थितिर्निकपाक्षनेत्रम् भूत्यै भवेन्मम भुजाङ्गसयाङ्गनाय बाह्यान्तरे मधुजिता त्रितकौसुभेया हारावलीयहरनीलमयी विभाति कामप्रदा भगवतो विकटाक्षमाला कल्याणमावतु मे कमलालयाय कालाम्बुदालिललितो रसिकैटवारे धाराधरे स्फुरधियाम् तदनिङ्गनेव मातुः समस्तजगताम् महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्ताम् प्रदम् प्रथमत किल यत्प्रभावात् माङ्गल्यभाजि मधुमाधिन्मन्मथेन मय्यापतिन्तदेहमान्तरमीक्षणार्धम् मन्दालसम् जग्मकरालयकन्यकाय दद्यादयानु द्रविडो द्रविडाम्बुदारा मजमीङ्गसिञ्चन विहाङ्गसि सौविषण्डे दोषकर्मघर मम वनीयचिराय दूराम् नारायणे प्रयणने नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययाद्रयाद्रा त्रिष्टात्रिविष्टपदाम् सुलभाम् लभन्ते दृष्टे प्रहष्टकमरोधर दीप्तिरिष्टाम् पुष्टिम् गृहीष्ट मम पुष्करभीष्टराय
गिरिदेवतेति गरुडा ध्वज सुन्दरेति शाकाम्भरीति शशिशेखरवल्लभेति श्रेष्ठे स्थिते प्रलयकेर्सुसंसितायै तस्यै नमोऽस्तु भुवने कगुरस्तरुणे श्रोत्यै नमो शुभकारमफलप्रसूत्यै रक्ते नमोऽस्तु रमणीयगुणार्णवायै शाक्ते नमोऽस्तु शतपात्रनिकेतनायै पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितारणोद्यतानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वाम् मुरारिहृदयेश्वरीम् भजे सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धास्तिभिः कनककुम्भमुखावसृष्टा सर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातः नमामि जगताम् जननीमशेषा लोकादिनादिगृहिणीमविताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापूरतैर्पाङ्गये अवलोकय माम किञ्चनानाम् प्रथमम् पात्रम् कृत्रिमम् दयाय स्तुवन्ति ये स्तुतभीरमुभीरवन्वहाम् त्रये मयि त्रिभुवनमातरम् रमाम गुणाधिका गुरुत्तरभाग्यभाविनो भवन्ति ते भुवि बुधभाविताशय ॐ श्रीकनकधाराय स्तोत्रम् सम्पूर्णम्